चलिए। अर्चितानामूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इंद्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तानमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सद्वावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा ध्यावा पृथ्व्योऽव्योश्च तथा नमस्यामि कृताञ्जलि देवर्षीणां जनितृं च सर्वलोक नमस्कृतान् अक्षयस्य सदा धातॄन्नमस्येऽहं कृताञ्जलि प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलि नमो घनेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपान् तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोम सूर्याग्निमूर्तय जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिण तेभ्यो अखिलेभ्यो योगिभ्य पितृभ्यो यत्मानस नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुज।